कुर्मः वा पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे वृन्दावनचरं वल्लभी जनवल्लभम् जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। इदानीं वयं यादवाभ्युदय महाकाव्ये प्रथमस्सर्गे स्मः। किञ्चित् पुनरावर्तनं कृत्वा अग्रे गमिष्यामः। वेदान्तदेशिक विरचित यादवाभ्युदय महाकाव्यस्य प्रथमसर्गे वयम् अन्तिमदशकं श्लोकदशकं प्रति आगच्छामः। अद्य तत्र देवानां भगवतः उपसर्पणं, भगवतः समीपगमनं, तत्र तेषां प्रार्थना, तेषां कष्टस्य विज्ञापनं, तन्निवारणस्य प्रार्थना, पुनः भगवतः स्तुतिः इत्येवं विधं देवानां वचनम् अस्माभिः पठ्यमानम् अस्ति कविवरेण यथा विरचितं। तत्र 86तमात् श्लोकात् सा पृथिवी ववन्दे इति एषः लघुवाक्यांशः अनुवर्तते। अद्य तु वयम् 88तमं श्लोकं पठिष्यामः, किन्तु त्रिभ्यः श्लोकेभ्यः एतत् अनुवर्तते। सा पृथिवी ववन्दे। सा पृथिवी इति पृथिव्याः इदानीं वर्णनम् एतेषु श्लोकेषु क्रियते। कीदृशी सा? इदानीमेव भगिनी स्मारितवती, तनुमध्या विशालाक्षी एवं तथा। इदानीं किम् उच्यते? पृथिवी भूदेवी यदा भगवन्तं नन्तुम् उद्यता तदा तस्याः शिरसि मयूरछत्रश्रियं मयूरछत्रश्रीः सम्पादिता। कथं? सामान्यतया राजमहिषीणां, राजस्त्रीणां छत्रं भवति शिरसि, धारयन्ति ताः। अत्र भूदेव्याः तत् कथं सम्पन्नम् इति चेत् तस्याः अलकाः सन्ति, केशाः कुटिलकेशाः अलकाः उच्यन्ते। अलकानां सुगन्धेन आकृष्टाः भ्रमराः परितः भ्रमन्ति। तैः भ्रमरैः एतत् मायूरछत्रशोभा सम्पादिता अस्ति। अतः वस्तुतः अलकानां सुगन्धेन एव भ्रमराः आकृष्टाः, किन्तु तत् कथं शोभते? मायूरछत्र सम्पत् श्रीः शोभा इव तत् दृश्यते इति अत्र वर्णनम्। श्लोकं पठामः। आबद्धमण्डलैर्भृङ्गैः अलकामोदमोहितैः अयत्नलब्धां बिभ्राणा मायूरच्छत्रसम्पदम् आबद्धमण्डलैर्भृङ्गैः अलकामोदमोहितैः अयत्नलब्धां बिभ्राणा मायूरच्छत्रसम्पदम्
छत्रसम्पदम् आबद्धमण्डलैः भृङ्गैः अलकामोदमोहितैः अयत्नलब्धां बिभ्राणा मायूरच्छत्रसम्पदम् इति पदच्छेदः। अत्र वयं जानीमः यत् पूर्वतनात् श्लोकात् पूर्वमुक्तात् श्लोकात् अस्माभिः सा भूमिः भगवन्तं ववन्दे इति अध्याहरणीयं स्वीकरणीयं। तर्हि सा ववन्दे, सा भगवन्तं ववन्दे। कीदृशी सा? बिभ्राणा, धारयन्ती। कां बिभ्राणा, कां धारयन्ती ववन्दे? मायूरच्छत्रसम्पदम्। अत्र सम्पत् इत्युक्ते श्रीः शोभा इत्यर्थः। मायूरच्छत्रं न धारयति, मायूरच्छत्रसम्पदम् इति श्रीः। तादृशं भ्रमराणां यत् परिभ्रमणमस्ति तत्र तत् तथा दृश्यते। कीदृशीं मायूरच्छत्रसम्पदम्? अयत्नलब्धाम्, अनायासेन प्राप्ताम्। कैः तत् प्राप्तं? तद् मयूरछत्रं भृङ्गैः तत् सम्पादितम्, भ्रमरैः। कीदृशैः भृङ्गैः? अलकामोदमोहितैः। आमोदः इत्युक्ते गन्धः। केशानां गन्धेन आकृष्टैः मोहितैः भृङ्गैः। किं भृङ्गाः आकृष्टाः, किन्तु तत् कथं मायूरच्छत्रस्य शोभामावहति इति चेत् आबद्धमण्डलैः भृङ्गैः। मण्डलं कृत्वा केशपाशं परितः भ्रमन्ति किल, अतः आबद्धमण्डलैः। इदानीम् अन्वयवाक्यम् इत्थं भवति। अलकामोदमोहितैः आबद्धमण्डलैः भृङ्गैः अयत्नलब्धां मायूरच्छत्रसम्पदं बिभ्राणा सा भूमादेवी अथवा भूदेवी भगवन्तं ववन्दे। प्रतिपदार्थं पश्यामः। अलकामोदमोहितैः। अलकः नाम कुटिलकेशाः। कुन्तलानां केशानाम् आमोदः इत्युक्ते सौरभं, सुगन्धः। सौरभेण आकृष्टैः, ते भृङ्गाः आकृष्टाः भवन्ति तेन। आबद्धमण्डलैः, उपरि मण्डलं बद्ध्वा भ्रमद्भिः, ते भ्रमन्तः सन्ति, तैः भ्रमद्भिः भृङ्गैः भ्रमरैः। अयत्नलब्धाम्, अनायासेन प्राप्ताम्, अनायासलब्धां, प्रयत्नं विना एव प्राप्ताम्। सर्वेषां मयूरछत्र श्रीः सर्वासां न भवति, राजमहिषीणां भवति, किन्तु अत्र भूदेव्याः इदानीं तु तत् विज्ञप्त्यर्थम् आगता अस्ति, तथापि अत्र अनायासेन भृङ्गाणाम् एवं परिभ्रमणकारणात् सा श्रीः अत्र प्राप्ता अस्ति अनायासेन। मायूरच्छत्रसम्पदं, मयूरपत्रैः विरचिताम् आतपश्रियम्। सम्पत्, श्रीः, शोभा इति पर्यायपदानि भवन्ति। बिभ्राणा, बिभ्राणा नाम धारयन्ती, सा ववन्दे। धारयन्ती इति एकवचने एव भवति, प्रथमाविभक्त्यामेव भवति। बिभ्राणा धारयन्ती सा ववन्दे, सा वन्दनं कृतवती। अत्र तात्पर्यम् एवं भवति। कुटिलकेशपाशसौरभाकृष्टेन भ्रमरवृन्देन
भ्रमरसमूहेन देव्याः शिरसः उपरि भ्रममाणेन अनायासप्राप्तां मायूरातपत्रशोभाम् आवहन्ती भूमिः भगवन्तं ववन्ते। अत्र विशेष अंशः अस्ति, व्याख्यात्रा अपि निर्दिष्टं। मायूरच्छत्रं राजमहिषीणाम् उचितं मायूरच्छत्रधारणम् इति उक्तम् अस्ति। पुनः सम्पत् इति पदमस्ति किल, तत्र शोभार्थे अपि प्रयुज्यन्ते लक्ष्मी श्री कान्ति सम्पदः इति पदानि। शोभा इति पदम् इति अर्थं बोधयन्ति एतानि पदानि अपि। लक्ष्मी, लक्ष्मीः, श्रीः, कान्तिः, सम्पत् इत्येतानि पदानि। अतः यत्र समासान्ते एतानि पदानि भवेयुः तदा शोभा इति अर्थमपि भवितुम् अर्हति। राजश्रीः इति वदन्ति किल, तथा पदविवरणम्। अलकामोदमोहितैः, अलकानाम् आमोदः, अलकामोदः, आमोदः, परिमलः, सुगन्धः, सौरभम् इत्येतानि पदानि पर्यायपदानि। अलकामोदेन मोहिताः, अलकामोदमोहिताः तैः। आबद्धमण्डलैः, आबद्धं मण्डलं यैः ते, भृङ्गाः किल, आबद्धमण्डलाः तैः। अयत्नलब्धां, यत्नेन लब्धा, यत्नलब्धा, न यत्नलब्धा, अयत्नलब्धा ता। मायूरच्छत्रसम्पदम्, तद्धितान्तं पदं मायूरः इति। मयूरस्य इमे मायूराः, मायूराणां छत्रं मायूरच्छत्रं, मायूरच्छत्रस्य सम्पत् मायूरच्छत्रसम्पत् ता। मायूरच्छत्रसम्पदमिति द्वितीया। बिभ्राणा इति पदं, बिभर्ति इति क्रिया भृङ् धारणपोषणयोः, यथा दुधां धारणपोषणयोः इति भवति तथैव एतदपि भवति। बिभर्ति इति एकवचने, बिभ्रति इति बहुवचने। शानजन्तं पदम्, आकारान्तस्त्रीलिङ्गः, बिभ्राणा शब्दः, प्रथमा विभक्तिः, एकवचनं। क्षम्यताम्, अत्र आत्मनेपदी भवति, उभयपदी अस्ति। नो चेत् बिभ्रन् बिभ्रति इति भवति, शत्रन्तं पदम्। एवं मायूरच्छत्रसम्पदं, मायूरच्छत्रशोभाम् आवहन्ती भूदेवी ववन्दे इति श्लोकः। एकवारं श्लोकं पठामः। आबद्धमण्डलैर्भृङ्गैः अलकामोदमोहितैः अयत्नलब्धां बिभ्राणा मायूरच्छत्रसम्पदम्। अग्रिमं श्लोकं पश्यामः, 89तमः श्लोकः। अत्र पूर्वस्मिन् श्लोके तु भृङ्गाणाम् एवं भ्रमणं, तत्र मायूरच्छत्रशोभा इति परिणामः भवति। अत्र अतिशयोक्त्या कविः वर्णयति किं चेत्, भूदेवी यद्यपि शोके अस्ति, बहु पीडिता अस्ति दैत्यभारात्, तथापि भर्तुः दर्शनेन सा
कञ्चित् कालं सा स्वशोकं विस्मृतवती अस्ति। आनन्दबाष्पनयना जाता। एवं तस्याः नेत्राभ्यां पतन्ति अश्रूणि एव तस्याः वक्षस्थले मौक्तिकहार रूपं प्राप्नुवन्ति ते अश्रुबिन्दवः इति वर्णनमत्र। प्रियसन्दर्शनानन्दजनितैरश्रुबिन्दुभिः प्रियसन्दर्शनानन्दजनितैरश्रुबिन्दुभिः न्यस्तमौक्तिकनैपथ्यैः परिष्कृतपयोधरा प्रियसन्दर्शनानन्दजनितैरश्रुबिन्दुभिः न्यस्तमौक्तिकनैपथ्यैः परिष्कृतपयोधरा। पदच्छेदः प्रियसन्दर्शनानन्दजनितैः अश्रुबिन्दुभिः न्यस्तमौक्तिकनैपथ्यैः परिष्कृतपयोधरा सा ववन्ते इति सम्बन्धः पूर्वश्लोकात् श्लोकेन सह। कीदृशी सा ववन्ते इति अत्र अन्वय रचनायां प्रश्नः क्रियते। आकांक्षायां परिष्कृतपयोधरा सा ववन्ते। परिष्कृतम् इत्युक्ते अत्र भूषितम् अलङ्कृतम् इति अर्थः, न तु शुद्धीकृतम् इति अर्थः। अत्र तु भूषितम्। कैः परिष्कृतपयोधरा? न्यस्तमौक्तिकनैपथ्यैः। नैपथ्यं नाम आभरणम्। तत्र न्यस्तं तत्र पतितं किल, अश्रुबिन्दुः, अश्रुबिन्दवः पतिताः न्यस्तमौक्तिकनैपथ्यैः। कैः न्यस्तमौक्तिकनैपथ्यैः? अश्रुबिन्दुभिः। कैः अश्रुबिन्दुभिः? तत्र कारणम् अत्र उच्यते, प्रियसन्दर्शनानन्दजनितैः। अन्वयः प्रियसन्दर्शनानन्दजनितैः न्यस्तमौक्तिकनैपथ्यैः अश्रुबिन्दुभिः परिष्कृतपयोधरा सा ववन्ते। प्रतिपदार्थः प्रियसन्दर्शनानन्दजनितैः। प्रियस्य भर्तुः दर्शनेन प्राप्तः यः सन्तोषः, आनन्दः, तस्मात् समुत्पन्नैः इति अर्थः। न्यस्तमौक्तिकनैपथ्यैः। न्यस्त इत्युक्ते निवेशित अथवा स्थापित, निवेशित मौक्तिकनैपथ्यैः नाम आभरणैः। अश्रुबिन्दुभिः बाष्पवारिकणैः इत्युक्ते अश्रुबिन्दवः एव मौक्तिककणरूपम् आप्नुवन्ति इति अर्थः। परिष्कृतपयोधरा, अलङ्कृतपयोधरा, अलङ्कृतवक्षस्थला सा देवी ववन्ते। अस्य श्लोकस्य तात्पर्यम् इत्थमस्ति। भर्तुः दर्शनेन आह्लादिता भूदेवी अधर्मिजन्यक्लेशं क्षणं यावत् विस्मृत्य आनन्दबाष्पाकुलनयना सञ्जाता। तदा अश्रुबिन्दवः एव तस्याः पयोधरगत मौक्तिकमाल्यरूपतां प्राप्नुवन्। एतत्तु अतिशयोक्तिः भवति किल, अतः अलङ्कारः अपि अत्र अतिशयोक्तिरलङ्कारः। इत्थं शोभमाना पृथिवी भगवन्तं ववन्ते।
पदविवरणं पश्यामः। प्रियसन्दर्शनानन्दजनितैः, प्रियस्य सन्दर्शनं, प्रियसन्दर्शनं, प्रियसन्दर्शनस्य आनन्दः, प्रियसन्दर्शनानन्दः। यद्यपि अत्र विग्रहवाक्ये तृतीया वा पञ्चमी वा भवितुम् अर्हति, किन्तु समासनियमतः नियमप्रकारेण अनुमतिर्नास्ति इति कारणेन षष्ठी कृता। प्रियसन्दर्शनानन्दात् जनिताः, प्रियसन्दर्शनानन्दजनिताः तैः। न्यस्तमौक्तिकनैपथ्यैः, मौक्तिकानां नैपथ्यानि, मौक्तिकनैपथ्यानि आभरणानि, न्यस्तानि मौक्तिकनैपथ्यानि, न्यस्तमौक्तिकनैपथ्यानि तैः। अश्रुबिन्दुभिः, अश्रूणां बिन्दवः, अश्रुबिन्दवः तैः। परिष्कृतपयोधरा, परिष्कृतौ तन्नाम अलङ्कृतौ, पयोधरौ यस्याः सा परिष्कृतपयोधरौ, पयोधरा इति बहुव्रीहिः अत्र। श्लोकं पठामः। प्रियसन्दर्शनानन्दजनितैरश्रुबिन्दुभिः न्यस्तमौक्तिकनैपथ्यैः परिष्कृतपयोधरा। नवतितमः श्लोकः। एवं भूदेवी बाष्पाकुलनयना अत्यन्तम् आनन्दं प्राप्तवती। तदा तस्याः दक्षिणबाहुः स्फुरति, वामबाहुः स्फुरति, क्षम्यतां, दक्षिणेतरबाहुः वामबाहुः स्फुरति, स्पन्दते। तत्तु शुभसूचकं भवति स्त्रीणां विषये। कथं तद् स्फुरति, कथं तद् विचलितः भवति सः बाहुः इति चेत् परिरम्भ अभिलाषिणम् इव, यथा आलिङ्गार्थम् उत्सुकः इव सः बाहुः तथा स्पन्दते इति अत्र प्रियस्य आलिङ्गनार्थम् एवम् अत्र वर्ण्यते। पठामः। प्रस्फुरन्तं प्रियस्येव, प्रस्फुरन्तं प्रियस्येव परिरम्भाभिलाषिणम्, परिरम्भाभिलाषिणम् दक्षिणादितरं बाहुं, दक्षिणादितरं बाहुं दक्षिणाबह्वमन्यत, दक्षिणाबह्वमन्यत। प्रस्फुरन्तं प्रियस्य इव परिरम्भाभिलाषिणं दक्षिणात् इतरं बाहुं दक्षिणा बहु अमन्यत। बहु अमन्यत इति क्रिया, बहु मन्यते, प्रशस्तं मन्यते इति। का दक्षिणा, दक्षिणा नाम प्रवीणा, कुशला, दक्षा। कं बहु अमन्यत, प्रस्फुरन्तं दक्षिणात् इतरं बाहुं बह्वमन्यत। बाहोः प्रस्फुरणमस्ति किल, तत् सा प्रशस्तम् उत्तमम् इति चिन्तितवती। कथमिव, परिरम्भाभिलाषिणम् इव। कस्य परिरम्भः, परिरम्भः नाम आलिङ्गनं, प्रियस्य। अन्वयः दक्षिणा प्रस्फुरन्तं प्रियस्य परिरम्भाभिलाषिणम् इव स्थितं दक्षिणात् इतरं बाहुं बह्वमन्यत। दक्षिणा नाम प्रवीणा, कुशला, प्रस्फुरन्तं स्पन्दमानं, बाहुः स्पन्दते।
प्रियस्य परिरम्भाभिलाषिणम् इव पत्युः आश्लेषम् अभिलषन्तम् इव स्थितम्। आश्लेषः नाम आलिङ्गनम्। तथा स्थितं कथं स्थितम् इव पत्युः आश्लेषम् अभिलषन्तम् इव स्थितं। दक्षिणात् इतरं बाहुं वामबाहुं तत्रापि शाकुन्तले वयं पश्यामः कथं मम वामेतरबाहुः स्पन्दते इति तत्र दुष्यन्तः वदति। पुरुषाणां विषये तु दक्षिणबाहोः स्पन्दनं शुभसूचकं भवति, स्त्रीणां विषये तु वामः। बहु अमन्यत नाम शुभसूचकतया प्रशस्तं भावयति स्म सा भूदेवी। तात्पर्यमस्ति पतिं वन्दमानायाः भूदेव्याः वामबाहुः प्रियस्य आलिङ्गनाभिलाषी इव यत् अस्पन्दत तत् देवी शुभसूचकतया प्राशस्त्यात् बहुमेने। बहु प्रशस्तम् इदम् इति सा चिन्तितवती। अत्र विशेषांशः दत्तः अस्ति व्याख्यात्रा। वामभागश्च नारीणां श्रेष्ठः पुंसां तु दक्षिणः। दाने देवादिपूजायां स्पन्दे अलङ्करणेऽपि च इति। पदविवरणं प्रस्फुरन्तं तकारान्तः पुल्लिङ्गः प्रस्फुरत् शब्दः द्वितीया विभक्तिः एकवचनं शत्रन्तं पदं परिरम्भाभिलाषिणम् अभिलाषः अस्य अस्ति इति अभिलाषी बाहुः इति पदस्य विशेषणं परिरम्भस्य अभिलाषी परिरम्भाभिलाषी तम् परिरम्भः नाम आलिङ्गनम्। श्लोकः पठ्यते सकृत् प्रस्फुरन्तं प्रियस्येव परिरम्भाभिलाषिणं दक्षिणादितरं बाहुं दक्षिणाबह्वमन्यत। अत्र प्रासस्य अपि अनुप्रासस्य अपि सुन्दरः प्रयोगः। दक्षिणात् इतरं बाहुं दक्षिणाबह्वमन्यत। दक्षिण इति पदयोः पुनः बाहुः बह्वमन्यत इति। प्रस्फुरन्तं प्रियस्य इव तत्र पकारस्य प्रथमपङ्क्त्यां प्रासः भवति। एवं शब्दगतसौन्दर्यम् अर्थगतसौन्दर्यं चापि काव्ये विलसति। एतान् त्रीन् श्लोकान् अद्य वयं पठितवन्तः। अग्रिमवर्गे अनुवर्तयामः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्तिः शान्तिः शान्तिः।